अथ वेदोक्तं रात्रिसूक्तं ॐ रात्रेत्याद्यष्टर्चस्य सूक्तस्य कुशिकः सौभरो रात्रिर्वा भारद्वाजो ऋषिः रात्रिर्देवता गायत्री छन्दः देवी महात्म्यपाठे विनियोगः ॐ रात्रि व्यक्यदायति पुरुत्राधिव्यक्षभिः विश्वा अधिश्रियोधित ओर्वप्रा अमर्त्यानिवतो देव्युद्वतः ज्योतिषा बाधते तमः निरुस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमः सा नो अद्य यस्य वयं निते जायामन्न विक्ष्महि वृक्षेण वसतिं वयः निग्रामासो अविक्षत निपद्मन्तो निपक्षिणः निश्येनासश्च चिदर्तिनः यावया वृक्यं वृकं यवय स्तेन मूर्म्ये अथा नः सुतरा भव उपमा पेपिषत्तमः कृष्णं व्यक्तमस्थित उषरुणेव यातय उपते गायिवाकरं वृणीष्व दुहितर्दिवः रात्रिस्तोमं न जिज्ञुषे